हरि ओम हरि ओम हरि ओम हरि ओम हरि ओम हरि ओम मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। हरि ओम ओम लं पृथिव्यात्मकं गन्धं परिकल्पयामि। ओम हं आकाशात्मकं पुष्पं परिकल्पयामि। ओम यं वायव्यात्मकं धूपं परिकल्पयामि। ओम रं वह्न्यात्मकं दीपं दर्शयामि। ओम वं अमृतात्मकं नैवेद्यं निवेदयामि। ओम सों सर्वात्मकं सर्वोपचारं समर्पयामि। ओम श्री हनुमत् सहस्रनाम स्तोत्रम श्री हनुमते नमः। ओम अस्य श्री हनुमत् सहस्रनाम स्तोत्रमन्त्रस्य श्रीरामचंद्र ऋषिः अनुष्टुप् छन्दः। श्री हनुमान महारुद्रो देवता ह्रीं श्रीं ह्रूं ह्रं बीजं श्रीं शक्तिः कीली कीली भुवो कारेणेति कीलकं लंका विध्वंसनायेति कवचं मम सर्वो भद्रवशान्त्यर्थे सर्वकामसिद्ध्यर्थे च जपे विनियोगः। ओम ऐं ह्रीं हनुमते रामदूताय अंगुष्ठाभ्यां नमः। ओम लंका विध्वंसनाय तर्जनीभ्यां नमः। ओम अंजनीगर्भसंभूताय मध्यमाभ्यां नमः। ओम शाकिनी डाकिनी विध्वंसनाय अनामिकाभ्यां नमः। ओम कीली कीली भूकारेण विभीषणाय हनुमदेवाय कनिष्ठिकाभ्यां नमः। ओम ह्रीं श्रीं ह्रूं ह्रं फट् स्वाहा करतलकरपृष्ठाभ्यां नमः। अथ ध्यानम्। ओम प्रतप्तस्वर्णवरनाभं संरक्तारुणलोचनं सुग्रीवादियुतं ध्यायेत् पीताम्बरसमावृतं। गोष्पदे कृतवारीसं पुच्छमस्तकमीश्वरं ज्ञानमुद्रां च बिभ्राणं सर्वालङ्कारभूषितम्। अथ स्तोत्रं श्रीरामचन्द्र उवाच। हनुमान् श्रीप्रदो वायुपुत्रो रुद्रो नभोजरः। ओं मृत्युर्वीरवीरश्च ग्रामवासो जनाश्रयः। धनदो निर्गुणो कायो वीरो निधिपतिर्मुनिः। पिङ्गाक्षो वरदो वाग्मी सीताशोकविनाशनः। शिवः सर्वः परो व्यक्तो व्यक्ताव्यक्तो रसाधरः। पिङ्गकेशः पिङ्गरोमा श्रुतिगम्यः सनातनः। अनादिर्भगवान् देवो विश्वहेतुर्निरामयः। आरोग्यकर्ता विश्वेशो विश्वनाथो हरीश्वरः। भर्गो रामो रामभक्तः कल्याणप्रकृतिः स्थिरः। विश्वम्भरो विश्वमूर्तिर्विश्वाकारो अथ विश्वपः। विश्वात्मा विश्वसेव्यो अथ विश्वो विश्वहरो रविः। विश्वचेष्टो विश्वगम्यो विश्वधेयः कलाधरः। प्लवंगमः कपिश्रेष्ठो ज्येष्ठो वेद्यो वनेचरः। बालो वृद्धो युवा तत्त्वं तत्त्वगम्यः सखाहजः। अञ्जनाशुनोरव्यक्रो ग्रामख्यातो धराधरः। भूर्भुवः स्वरमहरलोको जनलोकस्तपोवयः। सत्यमोङ्कारगम्यश्च प्रणवो व्यापकोमलः। शिवधर्मप्रतिष्ठाता रामेष्ठः फाल्गुनी प्रियः। गोष्पदे कृतवारीसः पूर्णकामो धरापतिः। रक्षोघनः पुण्डरीकाक्षः शरणागतवत्सलः। जानकी प्राणदाता च रक्षः प्राणापहारकः। पूर्णः सत्यः पितवासा दिवाकरसमप्रभः। देवो ज्ञानविहारी च देवता भयभञ्जनः। भक्तोदयो भक्तलब्धो भक्तपालं तत्परः। द्रोणहर्ता शक्तिनीता शक्तिराक्षसमारिकः। अक्षघ्नो रामदूतश्च शाकिनी जीवहारिकः। भुवोकारहता रातिर्गर्वपर्वतमर्दनः। हेतुस्त्वहेतुः कांक्षश्च विश्वभर्ता जगद्गुरुः। जगन्नेता जगन्नाथो जगदीशो जनेश्वरः। जगद्धीतो हरिस्तेषो गरुडस्मयभञ्जनः।
पार्थध्वजो वायुपुत्रो मितपुच्छो मितविक्रमः ब्रह्मपुच्छः परब्रह्मपुच्छो रामेष्टकारकः सुग्रीवादियुतो ज्ञानी वानरो वानरेश्वरः कल्पस्थायी चिरञ्जीवी तपनश्च सदाशिवः सन्नतः सद्गतिर्भुक्ते मुक्तिदः कीर्तिदायकः कीर्तिः कीर्तिप्रदश्चैव समुद्रश्रीप्रदः शिवः भक्तोदयो भक्तगम्यो भक्तभाग्यप्रदायकः उदधिक्रमणो देवः संसारभयनाशनः वारधिबन्धनकृतविश्वजेता विश्वप्रतिष्ठितः लङ्कारिः कालपुरुषो लङ्केशगृहभञ्जनः भूतावासो वासुदेवो वसुस्ते भुवनेश्वरः श्रीरामरूपः कृष्णस्थो लङ्काप्रासादभञ्जकः कृष्णः कृष्णस्तुतः शान्तः शान्तिदो विश्वपावनः विश्वभोक्ता थमारत्नो ब्रह्मचारी जितेन्द्रियः ऊर्ध्वगोलाङ्गुलिमाली लाङ्गुलाहतराक्षसः समीरतनुजो वीरो वीरतारो जयप्रदः जगन्मङ्गलदः पुण्यः पुण्यश्रवणकीर्तनः पुण्यकीर्तिः पुण्यगतिर्जगत्पावन पावनः देवेशोजितमारुत्थो रामभक्तिविधायकः ध्याता ध्येयोलयः साक्षी चेता चैतन्यविग्रहः ज्ञानदः प्राणदः प्राणो जगत्प्राणः समीरणः विभीषणप्रियः शूरः पिपलाश्रयः सिद्ध्यदः सिद्धः सिद्धाश्रयः कालो महोक्षः कालजान्तकः लङ्केशनिधनस्थायी लङ्कादाहक ईश्वरः चन्द्रसूर्याग्निनेत्रश्च कालाग्निः प्रलयान्तकः कपिलः कपीशः पुण्यराशिर्द्वादशराशिगः सर्वाश्रयो प्रमेयात्मा रेवत्यादिनिवारकः लक्ष्मणप्राणदाता च सीताजीवनहेतुकः रामध्येयो ऋषिकेशो विष्णुभक्तो जटिबली दीवारी दर्पः होता धाता कर्ता जगत्प्रभुः नगरग्रामपालश्च शुद्धो बुद्धो निरत्रपः निरञ्जनो निर्विकल्पो गुणातीतो भयङ्करः हनुमांश्च दुराराध्यस्तपःसाध्यो महेश्वरः जानकीधनशोकोत्थतापहर्ता परात्परः वाङ्मयः सद्रूपः कारणं प्रकृतेः परः भाग्यदो निर्मलो नीता पुच्छलङ्काविदाहकः पुच्छबद्धयातु धानो यातु धानरिपुप्रियः छायापहारे भूतेषु लोकेशः सद्गतिप्रदः प्लवङ्गमेश्वरः क्रोधः क्रोधसंरक्तलोचनः सौम्यो गुरुः काव्यकर्ता भक्तानां च वरप्रदः भक्तानुकम्पी विश्वेशः पुरोहितः पुरन्दरः क्रोधहर्ता तमोहर्ता भक्ता भयवरप्रदः अग्निर्विभावशूरभास्वान्यमो निर्ऋतिरेव च वरुणो वायुः गतिमानो वायुः कुवीरीश्वरः रविचन्द्रः कुजः सौम्यो गुरुः काव्यः शनैश्चरः राहुः कीर्तिर्मरुद्धोता दाता हर्ता समीरजः मकरीकृतदेवारिर्दैत्यारिर्मधुसूदनः कामः कपिः कामपालः कपिलो विश्वजीवनः भागीरथीपदाम्भोजः सेतुबन्धविशारदः स्वाहा स्वधा हविः कव्यं हव्यवाह प्रकाशकः स्वप्रकाशो महावीरो लघुरुचितविक्रमः उज्जैनोज्जैन गतिमानो सद्गतिः पुरुषोत्तमः जगदात्मा जगद्योनिर्जगदन्तो ह्यनन्तकः विपास्मा निष्कलङ्कोत्थ महान् महदं कृतिः खङ्वायुः पृथिवी चापो बह्निर्दिग्पाल एव च क्षेत्रज्ञः क्षेत्रहर्ता च पल्वलीकृतसागरः हिरण्यमयः पुराणश्च खेचरो भोचरो मरः हिरण्यगर्भः श्रुत्रात्मा राजराजो विशाम्पतेः वेदान्तवेद्य उद्गीतो वेदवेदाङ्गपारगः प्रतिग्रामस्थितिः सद्यः स्फूर्तिदाता गुणाकरः नक्षत्रमाली भूतात्मा सुरभिः कल्पपादपः चिन्तामणिर्गुणनिधिः प्रजाधारो ह्यनुत्तमः पुण्यश्लोकः पुरारातिर्ज्योतिष्मं सर्वरीपतिः किलकिलारावसंत्रस्तभूतप्रेतपिशाचकः ह्रीनत्यहरः सूक्ष्मः स्थूलः सर्वगतिः पुमान् अपस्माहरः स्मर्ता
श्रुतिर्गाथा स्मृतिर्मनुः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं यतीश्वरः नादरूपः परं ब्रह्म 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 पुरातनः एकोनेको जनः शुक्लः स्वयं ज्योतिर्नाकुलः ज्योतिर्ज्योतिर्नादिश्च सात्विको राजसत्तमः तमोहर्ता निरालम्बो निराकारो गुणाकरः गुणाश्रयो गुणमयो बृहत्कर्मा बृहद्दशाः बृहद्धनुर्बृहत्पादो बृहन्मूर्धा बृहत्तनः बृहत्कर्णो बृहन्नासो बृहद्बाहुर्बृहत्तनुः बृहजानुर्बृहत्कार्यो बृहत्पुच्छो बृहत्करः बृहद्गतिर्बृहत्सेव्यो बृहलोकफलप्रदः बृहच्छक्तिर्बृहद् वाञ्छाफलदो बृहदीश्वरः बृहलोक नुतो दृष्टा विद्यादाता जगत्पुरुः देवाचार्यः सत्यवादी ब्रह्मवादी कलाधरः सप्तपातालगामी च मलयाचल संश्रयः उत्तरासा स्थितः श्रीदो दिव्यौखधीवसः खगः शाखामृगः कपिन्द्रोत्थ पुराणश्रुतिचञ्चुरः चतुर्ब्राह्मणो योगी योगगम्यः परावरः अनादिनिधनो व्यासो वैकुण्ठः पृथ्वीपतिः अपराजितो जितारातिः सदानन्दोदयायुतः गोपालो गोपतिर्गोप्ता कलिकालपराशरः मनोवेगी सदा योगी संसारभयनाशनः तत्प्रदाताथ तत्तज्ञस्तत्त्वं तत्त्वप्रकाशकः शुद्धो बुद्धो नित्यमुक्तो भक्तराजो जयत्यतः प्रलयो मितमायाश्च मायातीतो विमत्सरः मायाभर्जितरक्षाश्च मायानिनमितविष्टपः मायाश्रवश्च निर्लेपो मायानिवर्तकः सुखं सुखी सुखप्रदो नागो महेशकृत्संस्तवः महेश्वरः सत्यसंघः शरभः कलिपावनः सहस्रकन्धरबलविध्वंसन् विचक्षणः सहस्रबाहुः सहजो द्विबाहुर्द्विभुजो मरः चतुर्भुजो दशभुजो हयग्रीवः खगाननः कपिभक्तः कपिपतिर्नरसिंहो महादितिः भीषणो भावगो बन्धो वाराहो वायुरूपप्रतिलक्ष्मण प्राणदाता च पराजितदशाननः पारिजातनिवासी च बटुर्वचनकोविदः स्वस्यास्य विनिर्मुक्तः संहिता प्राणहारकः लङ्कालङ्कारविध्वंसे दखदंशकरूपभ्यकरात्रे सञ्चारकुशलो रात्रिचरगृहाग्निदः किङ्करान्तकरो जम्बुमाली हन्तोग्ररूपभ्यक आकाशचारी हरिगो मेघनादरनोत्सुकः मेघगम्भीरनिन्दो महारावणकुलान्तकः कालनेमी प्राणहारी मकरी शापमोक्षदः रसोरसज्ञः सम्मानोरूपं चक्षुश्रुतिर्वचः घ्राणो गन्धः स्पर्शनं च स्पर्शोऽहङ्कारमानगः नीतिनीतीति गम्यश्च वैकुण्ठभजनप्रियः गिरीशो गिरिजाकान्तो दुर्वासाः कविरङ्गिराः भृगुर्वसिष्ठसत्यवनो नारदस्तुम्बरो मलः विश्वक्षेत्रो विश्वबीजो विश्वनेत्रश्च विश्वपः याजको यजमानश्च पावकः पितरस्तथा सदा बुद्धेः क्षमा चन्द्रा मन्त्रो मन्त्रितासुरः राजेन्द्रो भूपतिरुण्डमाली संसारसारथिः नित्यसम्पूर्णकामश्च भक्तकामधुकोत्तमः गणपः केशवो भ्राता पिता माता च मारुतिः सहस्रमूर्धानेकास्यः सहस्राक्षः सहस्रपात् कामजित कामदहनः कामः कामफलप्रदः मुद्रापहारी रक्षोघ्नः क्षितिभारहरो बलः नखदंष्टायुधो विष्णुर्भक्ताभय वरप्रदः दर्पः दर्पदो दंष्टास्तमूर्तिमूर्तिमान् महानिधिर्महाभागो महाभर्गो महर्षितः महाकारो महायोगी महातीजा महादितिः महाशनो महानादो महामन्त्रो महामतिः महागमो महोदारो महादेवात्मको विभुः रुद्रकर्मा क्रूरकर्मा रत्ननाभः कृतागमः अम्भोधिलङ्घनः सिंहः सत्यधर्मप्रमोदनः जितामृत्युजयः सोमो विजयो वायुनन्दनः जीवदाता सहस्रांशुर्मुकुन्दो भूरि दक्षिणः
सिद्धार्थः सिद्धिदः सिद्धसंकल्पः सिद्धहेतुकः सप्तपातालचरणः सप्तर्षिगणवन्दितः सप्ताब्धे लङ्घनो वीरः द्विपूर्वमण्डलः सप्ताङ्गराज्यसुखदः सप्तमात्रने सेवितः सप्तस्वरलोकमुक्तः सप्तहोताश्वराश्रयः सप्तछन्दोनिधिः सप्तछन्दः सप्तजनाश्रयः सप्तसामोपगीतश्च सप्तपातालसंश्रयः मेघादः कीर्तिदः शोकहारी दूरभाग्यनाशनः सर्वरक्षाकरो गर्भदोषः पुत्रपौत्रदः प्रतिवादी मुखस्तंभो रुष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः नवद्वारपुराधारो नवद्वारनिकेतनः नरनारायणस्तुत्यो नवनाथमहेश्वरः मेखली खपचे खड्गे भ्राजष्णुर्जिष्णुसारथिः बहुयोजनविस्तीर्णपुच्छः दुष्टग्रह निहंता च पिशाचग्रहघातकः बालग्रहविनाशी च धर्मनेता कृपाकरः उग्रकृत्यचोग्रवेग उग्रनेत्रः शतक्रतुः शतमन्योन्नतः स्तुत्यः स्तुतिः स्तोता महाबलः समग्रगुणशाली च व्यक्तो रक्षो विनाशकः रक्षो विनीताहो ब्रह्मेशः श्रीधरो भक्तवत्सलः मेघनादो मेघरूपो मेघवृष्टिनिवारकः मेघजीवन हेतुश्च मेघश्यामः परात्मकः समीरतनयो योद्धा नित्यविद्या विशारदः अमोघो मोघदृष्टिश्च इष्टदो अरिष्टनाशनः अर्थो नरथापहारी च समर्थो रामसेवकः अरथीबन्ध्यो सुरारातिः पुण्डरीकाक्षात्मभो संकर्षणो विशुद्धात्मा विद्याराशिः सुरेश्वरः औचलो धारको नित्यः सेतुकृतरामसारथिः आनन्दः परमानन्दो मत्स्यः कुर्मो निराश्रयः बाराहो नारसिंहश्च वामनो जमदग्निजः रामः कृष्णः शिवो बुद्धः कल्की रामाश्रयो हरिः नन्दी भृङ्गी च चण्डी च गणेशो गणसेवितः सेवितः कर्माध्यक्षः सुराध्यक्षो विश्रामो जगतीपतिः जगन्नाथः कपीशश्च सर्वावासः सदाश्रयः सुग्रीवादिस्तुतो दान्तः सर्वकर्मा प्लवङ्गमः नखदारीतरक्षाश्च नखयुद्धविशारदः कुशलः शोधनः शेषो वासुकिस्तक्षकस्तथा शरणवर्णो बलाढ्यश्च पुरुजेता धनासनः केवल्यरूपः केवल्यो गरुडः पनगोरगः किलकिलारावः तारातिर्गर्भपर्वतभेदनः वज्राङ्गो वज्रदंष्टश्च भक्त वज्रनिवारकः नखायुधो मणिग्रीवो ज्वालामाली च भास्करः क्रोधप्रतापस्तपनो भक्ततापनिवारकः शरणं जीवनं भोक्ता नानाचेष्टो ह्यो चञ्चलः स्वस्तिमान् स्वस्तिदो दुःखशातनः पवनात्मजः पावनः पवनः कान्तो भक्तागः सहनो बली मेघनाद रिपुरमेघनाद संहतराक्षसः क्षरोक्षरो विनीतात्मा वानरेशः शताङ्गतिः श्रीकण्ठः शतकण्ठश्च सहायः सहनायकः स्थूलश्च नरुर्भर्गो दिव्यः संस्कृतिनाशनः अध्यात्मविद्यासारश्च ह्योधात्मकुशलः सुधिः अकल्मषः सत्यहेतुः सत्यदः सत्यगोचरः सत्यगर्भः सत्यरूपः सत्यः सत्यपराक्रमः अञ्जनाप्राणलिङ्गश्च वायुवंशोद्भवः शुभः भद्ररूपो रुद्ररूपः स्वरूपश्चित्ररूपघृकमैनाकवन्दितः सूक्ष्मदर्शनो विजयो जयः प्रान्तदिङ्मण्डलो रुद्रः प्रकृतिकृतविक्रमः कम्बुकण्ठः प्रसन्नात्मा हृष्वनाशो विकोदरः लम्बोष्ठः कुण्डली चित्रमाली योगविदम्बरः
विपश्चित कविरानंद विग्रहो नल्पशासनः फाल्गुने शुणुरव्यक्रो योगात्मा योग तत्परः योगविद योगकर्ता च योगयोनिर्दिगम्बरः अकारादि हकारांतर वर्ण निर्मित विग्रहः उल्लूखलमुखः सिद्ध संस्तुतः प्रथमेश्वरः उल्लूखलमुखः सिद्ध संस्तुतः प्रमथेश्वरः शीलश्चजङ्घः शीलश्चजानुः शीलश्चपाणिः शिखाधरः सुशर्मामित्सरमा च नारायणपरायणः जिष्णुर्भविष्णुः रोचष्णुर्ग्रसिष्णुः स्थाणुरेव च हरिरुद्रानुशेकोऽतिकम्पनो भूमिकम्पनः गुणप्रवाहः सूत्रात्मा वितरागस्तुतिप्रियः नागकन्या भयध्वंसी रुक्मवर्णः कपालभृत अनाकूलो भवोपायो नपायो वेदपारगः अक्षरः पुरुषो लोकनाथ ऋक्ष प्रभु रद्रढः अष्टांगयोगफलभूको सत्यसंघः पुरुषकृतः शमशानस्थाननीलयः प्रेतविद्यावनक्षमः पंचाक्षरपरः पंचमात्रिको रंजनध्वजः योगिनी वृंदबन्धस्य शत्रुघ्नोऽनन्तविक्रमः ब्रह्मचारीन्द्रिये रिपुरधृतदण्डो दशात्मकः अप्रपञ्चः सदाचारः सुरसेनाविदारकः वृद्धः प्रमोद आनन्दः सप्तद्वीप फतिन्धरः नवद्वारपुराधारः प्रत्यगः सामगायिकः खट चक्रधाम स्वरलोकाभय कृणमानदो मदः सर्ववस्यकरः शक्तिर्नन्तोऽनन्तमङ्गलः अष्टमूर्तिर्नयोपेतो विरूपः सुरसुन्दरः धूमकेतुर्महाकेतुः सत्यकेतुर्महारथः नन्दिप्रियः स्वतन्त्रश्च मेखलीडमरुप्रियः लोहाङ्गः सर्वविधन्दे खण्डलः सर्व ईश्वरः फलभूपफलहस्तश्च सर्वकर्मफलप्रदः धर्माध्यक्षो धर्मपालो धर्मो धर्मप्रदोऽर्थदः पंचविंशतितत्त्वविस्तारको ब्रह्मतत्परः श्रीमार्गवस्तिर्भीमः सर्वदुःखनिबर्हणः ऊर्ध्वश्वान्नस्कलः शूली मूलिर्गर्जनिशाचरः रक्ताम्बरधरो रक्तो रक्तमाल्यो विभूषणः वनमाली शुभांगश्च श्वेतः श्वेताम्बरो युवा जयो जय परिवारः सहस्रवदनः कपिः शाकिनी डाकिनी यक्ष रक्षो भूत प्रभंजकः सद्यो जातः कामगतिर्ज्ञानमूर्तिर्यशस्करः शम्भुतेजाः सार्वभौमो विष्णुभक्तः प्लवंगमः चतुर्नवति मंत्रज्ञः पूलश्चबलदर्पः सर्वलक्ष्मीप्रदः श्रीमानङ्गतप्रियरीडितः स्मृतिबीजः सुरेशानः संसारभयनाशनः उत्तमः श्रीपरिवारः श्रीतो रुद्रश्च कामधुक् श्रीमन्त्रमहार्णवे पूर्वखण्डे नवम तरङ्गे श्रीरामकृतं श्रीहनुमत्सहस्रनामस्तोत्रं श्रीमहावीरचरणैरर्पितं श्रीमहावीरचरणैरर्पितं श्रीमहावीरचरणैरर्पितं। दोस्तों, ये टूटी फूटी भाषा में मैंने ये रिकॉर्ड किया है, आपको भेजता हूँ, आप देखना। गलती हो तो मुझे माफ़ कर देना। इसको रोज़ आप सुन सकते हैं। हनुमान जी का सहस्रनाम स्तोत्र है ये।